श्रीगुरुभ्यो नमः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। विवेकचूडामणेः प्रकृतः अवसरः वर्तते सूक्ष्मशरीरस्य निरूपणम् इति। तत्रापि बाह्यानां करणानां निरूपणं पूर्वेषु श्लोकेषु अस्माभिः दृष्टम्। तदनन्तरम् एकमेव अंतःकरणं कथं मनः, बुद्धिः, अहङ्कारः, चित्तम् इति चतुर्धा विभज्यते इत्यपि अंशः अस्माभिः अवलोकितः। तम् अंशं पुनः स्मारयितुं तं श्लोकमहं पठामि। निगद्यते अन्तःकरणं मनोधीः अहङ्कृतिश्चित्तमिति स्ववृत्तिभिः मनस्तु सङ्कल्पविकल्पनादिभिः बुद्धिः पदार्थाध्यवसाय धर्मतः। तदनन्तरम् अत्राभिमानादहमित्यहङ्कृतिः स्वार्थानुसन्धानगुणेन चित्तम्। पश्यन्तु, अत्र अर्थग्रहणावसरे षडपि पादाः मिलित्वा एव योजनीयाः। यतः अस्मिन् श्लोके आदौ द्वाभ्यां पादाभ्यां मनः, धीः, अहङ्कृतिः, चित्तम् इति वृत्तिभेदेन एकमेव अन्तःकरणं लोके व्यवह्रियते इति उक्त्वा, तृतीयपादे मनसः विषये उच्यते सङ्कल्पविकल्पनाद्विकं यस्यां वृत्तौ भवति सा वृत्तिः मनः इति, निश्चयः अध्यवसायः यस्यां वृत्तौ भवति सा वृत्तिः बुद्धिः इति जातम्। तदनन्तरं अन्तःकरणं यदि अहम् इत्याकारात्मकं भवति तर्हि अहङ्कारः इत्युच्यते। ततश्च चित्तं नाम किं? स्वार्थानुसन्धानगुणेन स्वस्य सुखं निमित्तीकृत्य स्मरणात्मिका या अन्तःकरणवृत्तिर्भवति सा चित्तमित्युच्यते। इत्येतावत्पर्यन्तं विचारः जातः। तथा च एतस्य पूर्वतनाः श्लोकाः बाह्यानां करणानां विषये उल्लिखितवन्तः। अयं श्लोकः अथवा एतत् श्लोकद्वयं मिलित्वा अन्तरिन्द्रियस्य अन्तःकरणस्य विभागान् क्रमेण निरूपयति, अथवा एतौ श्लोकौ निरूपयतः इति जातः। ततः अग्रिमः श्लोकः वर्तते। 17 अवयवेषु एतावता 12 अवयवाः अस्माभिः अवलोकिताः। 5 ज्ञानेन्द्रियाणि, 5 कर्मेन्द्रियाणि, चित्तसहितं बुद्धिः, अहङ्कारसहितं मनः इति द्वयं। तत्र यद्यपि 4 इति विभागः नास्ति, मनः बुद्धिः इति द्वयमेवादाय 2 इति विभागः। तथा च 12 अवलोकनम् अस्माभिः कृतम्। ततः अग्रिमः श्लोकः अवशिष्टानां 5 अवयवानाम् अर्थात् 5 प्राणानां विषये वर्तते। श्लोकं पाठयामि। विमला महोदय अनुवादं कुर्वन्ति वा? आम् महोदय। प्राणापानव्यानोदानसमानाः प्राणापानव्यानोदानसमानाः भवत्यसौ प्राणः स्वयमेव वृत्तिभेदाद्विकृतेः भेदात् सुवर्णसलिलादिवत् अत्र पाठान्तरमपि अस्ति। भेदात् सुवर्णसलिलवत् इत्यपि अस्ति, किन्तु कोऽपि क्लेशः नास्ति। यतः उदाहरणं मनसि निधाय आचार्यैः अत्र आदिशब्दः योजितः इति अन्वयः अस्माभिः प्राप्तुं शक्यते। पुनः अहं श्लोकं पठामि।
प्राणापानव्यानोदानसमाना भवत्यसौ प्राणः स्वयमेव वृत्तिभेदात् विकृतेर्भेदात् सुवर्णसलिलादिवत्। पदविभागं पश्यामः। प्राणापानव्यानोदानसमानाः इति एकमेव पदं भवति। असौ प्राणः स्वयं एव वृत्तिभेदात् विकृतेः भेदात् सुवर्णसलिलादिवत्। समस्तं समस्तं पदमस्ति अत्र। एकः प्राणः, यद्यपि एकः एव प्राणः अस्ति, सः वृत्तिभेदात् पञ्चधा विभज्यते। के ते पञ्च प्रकाराः, पञ्चभेदाः के इति यदि प्रश्नः अस्ति, तत्र संख्येयविषयकं प्रश्नं समाधातुम् आचार्याः वदन्ति। एकः चेदपि वायुः शरीरान्तः सञ्चारी प्राणः इत्युच्यते। एकोऽपि प्राणः पञ्च नाम्ना व्यवह्रियते, पञ्चभिः नामभिः व्यवह्रियते। प्राणः, अपानः, व्यानः, उदानः, समानः इति ते पञ्च प्रकाराः। असौ एकः अपि प्राणः प्राणापानव्यानोदानसमानाः भवति। कथं भवति? एकः धनिकः अस्ति चेत् सः एकः एव धनिकः, सः पञ्चधा कथं भवति? इत्थम् एकः घटः अस्ति चेत् सः एक एव घटः, पञ्चधा कथं भवति इति चेत् अयं वायुः अथवा प्राणः परिणामी वर्तते। तत्तद्देशम् अनुसृत्य स्वकीयं कार्यम् अनुसृत्य भिन्नं भिन्नं नाम अथवा संज्ञां प्राप्नोति। अत एव वृत्तिभेदात् विकृतेः भेदात् स्वयमेव तेन रूपेण भवति इति योजना। एकदा योजनां वदामि। विकृतेः भेदात् सुवर्णसलिलवत् असौ प्राणः वृत्तिभेदात् स्वयं एव प्राणापानव्यानोदानसमानाः भवति इति योजना। आदौ वयम् उदाहरणांशम् अवलोकयामः। उदाहरणस्य अंशः वर्तते सुवर्णसलिलादिवत्। सुवर्णः अस्माभिः ज्ञायते, हेमा, हिरण्यम् इत्यादि अनेकैः नामभिः अस्य खनिजस्य लोके व्यवहारः भवति। शुद्धं यत् सुवर्णं तत् व्यवहाराय योग्यं तावत् न भवति। यतः लोके सुवर्णस्य आभरणानां धारणम् इत्येव सर्वैः क्रियते। साक्षात् सुवर्णमेव हस्ते न धरन्ति, कण्ठे कुत्रचिदपि देहे केवलं सुवर्णं न धरन्ति, यतः तस्य व्यवहारयोग्यता न भवति। किन्तु तत् परिणमते केनचित् आकारेण, अन्येन आकारेण सुवर्णस्य विकारः भवति। तत्र भिन्नं भिन्नं नाम वर्तते इति वदामः। संस्कृते सुवर्णस्य कृते हाटकम् इत्यपि शब्दः वर्तते। ततः इदं सुवर्णं कटकं, कुण्डलं, स्रक्, माला, कङ्कणं, मेखला, अङ्गुलीयकं, किरीटम् इत्थं कवचम्, अनेकानि नामानि अथवा अनेके आकाराः एकस्यैव सुवर्णस्य भवितुमर्हन्ति। इदानीं किरीटं सुवर्णं न वा इति चेत् सुवर्णमेव, अङ्गुलीयकं सुवर्णं न वा इति चेत् सुवर्णमेव। इत्थम् अन्यदपि यत्किञ्चित् आभरणं हस्ते निधाय व्यवहारं कुर्मः अथवा विवेकेन अवलोकयामः, सर्वमपि सुवर्णम् इत्येव वदामः। भवान् किं धृतवान् अस्ति अथवा भवती किं धृतवती इति यदि प्रश्नं कुर्मः लोके, अहं सुवर्णं धृतवान् अस्मि अथवा अहं सुवर्णं धृतवती अस्मि इत्येव उत्तरं वदन्ति। तत्र सर्वत्रापि सौवर्णम् अथवा सुवर्णत्वमिति अस्त्येव। अतः तस्य आभरणस्य नाम अन्यदस्ति चेदपि तत् स्थानम् अनुसृत्य संज्ञा अन्या चेदपि मूलतः तत्सर्वं सुवर्णमेव भवति
प्रकृतिभूतं सुवर्णं तस्य विकारः भवति अङ्गुलीयकम् आभरणं माला किरीटं कवचं कुण्डलम् इत्यादि तथा च एकं चेदपि सुवर्णम् अन्यस्मिन् आकारे यदि भवति तर्हि अन्यत् अन्यत् नाम अन्यत् संज्ञां च प्राप्नोति। तदेव इदानीं सुवर्णस्य उदाहरणं दर्शितवन्तः। अन्यदेकम् उदाहरणमस्ति सलिलावत् इति। सलिलं नाम जलम् उदकम् इत्यर्थः। तदपि जलं भिन्नं भिन्नं नाम प्राप्नोति। जलं कथं भिन्नं भिन्नं नाम प्राप्नोति इति चेत् जलं यदि घनीभूतं भवति तदानीं करकम् इति नाम्ना उच्यते। करकं नाम ऐस् मञ्जुगड्डे तद् विवक्षितं। हिम इति नाम्ना उच्यते। अनन्तरं तदेव जलं यदि द्रवरूपी भवति तदानीं द्रवजलम् इति उच्यते। तस्मिन्नेव जले यत्किञ्चित् मिश्रितं भवति चेत् फेनः आगच्छति। फेनः नाम नोरे इति कन्नडभाषायां वदामः। तदागच्छति। जलस्यैव सा परिणामः। सोऽपि यद्भवति तद् न विवक्षितं मया। फेनकं यदस्ति तद् न विवक्षितं, किन्तु केवलं फेनः यदस्ति तत् जलस्य कश्चन परिणामः अथवा बुद्बुदः बबल्स् गुळ्ळे इति कन्नडे वदामः। तादृशं सर्वमपि जलस्यैव कश्चन परिणामः भवति। तथा च जलरूपी एकः मूलः पदार्थः अन्येन कार्यात्मना विकारात्मना परिणामं प्राप्नोति। इदानीं फेनः बुद्बुदः करकं जलम् अन्यदित्येव व्यवह्रियते। तथापि तद्वस्तुतः किं सलिलमेव। तथा च एकमेव सुवर्णं स्वस्य विकारभेदात्। विकारः नाम परिणामः इत्यर्थः। मूलं शुद्धं सुवर्णमस्ति, तत् साक्षात् व्यवहारयोग्यं नास्ति। अतः किं करोमि, एकस्यां मूषायां संस्थाप्य अन्यस्य आभरणस्य आकारं स्वरूपं प्राप्नोमि। तथा प्राप्य अन्यत् किञ्चित् नाम दत्वा तथा व्यवहारं करोमि। समानरूपेण एकमेव जलम् अन्येन नाम्ना व्यवह्रियते इति लोके दृश्यते। अतः प्रकृतिभूतम् एकं चेदपि तद्विकाराः अनेके भवन्ति। तेषु विकारेषु अन्यत् नाम भवति, अन्याः संज्ञाः भवन्ति इत्यत्र लोके बहूनि उदाहरणानि सन्ति। समानरूपेण तुल्यया रीत्या एकः अपि प्राणः अनेकधा नामनिर्देशनं प्राप्नोति। नामनिर्देशने कारणं किम् इति चेत् वृत्तिभेदः। सः किमाकारकः, किं कार्यं करोति, कस्मिन् देशे वर्तते इत्यादिकं विमृश्य तत्र शास्त्रज्ञाः अथवा पूर्वतनाः विद्वांसः भिन्नं भिन्नं नाम योजितवन्तः सन्ति। तद्वयं क्रमेण पश्यामः। प्राणः, अपानः, व्यानः, उदानः, समानः इति एकस्यैव प्राणस्य 5 प्रकाराः सन्ति। अस्य विस्तरेण अर्थं जानीमः। इदानीं ज्ञास्यामः। प्राणो नाम प्राग्गमनवान् नासाग्रस्थानवर्ती। पश्यन्तु, अस्माभिः जीवैः सर्वैः अपि जन्तुभिः श्वासोच्छ्वासः क्रियते। एतत् प्रति मुख्यतया कारणीभूतः हृदयादग्रभागे यः वर्तते, नासाग्रस्थानेषु यः निरन्तरं सञ्चरति, श्वासः उच्छ्वासः निश्वासः, श्वासं वायुम् अन्तः स्वीकुर्मः बहिः त्यजामः, तथा अयं प्राणः शरीरं रक्षति। अतः प्राणन व्यापारादेव श्वासोच्छ्वासरीति व्यापारादेव अस्य प्राणः इति संज्ञा अस्ति। तथा प्राणः इति संज्ञा किमर्थमिति चेत् प्राग्गमनवान्, आदौ गच्छति, प्रथमतः गच्छति अयम्। अतः प्राग्गमनवान् इति कृत्वा प्राणः इति संज्ञा। अयं कुत्र भवति इति चेत् नासाग्रस्थानवर्ती। अस्माकं नासिका या वर्तते, घ्राणेन्द्रियं यत् सन्निहितमस्ति तत्र एव अस्य सञ्चारः भवति। द्वितीयः वायुः अथवा द्वितीयः प्राणः वर्तते, द्वितीयः प्राणविशेषः वर्तते अपानः।
अपानो नाम कः इति चेत् अवाग्गमनवान् शरीरस्य अधोभागं गच्छति अन्तः अस्माभिः यत्किञ्चित् खाद्यते तत् अपानः अधः नयति अतः अवाग्गमनवान् अवाग् इति शब्दस्य अधः इत्यर्थः अवाग्गमनवान् अधोगमनसामर्थ्यं यस्य वर्तते सः वायुः अपानः इत्युच्यते पाय्वादिस्थानेषु अयं भवति व्यानः उपरि प्राणः भवति अधः अपानः भवति उभयोः मध्ये यः भवति सः व्यानः सः विश्वगमनवान् प्राणः ऊर्ध्वमेव गच्छति उपरि बहिर्गच्छति नासादिद्वारा अपानः अधोभागद्वारा बहिर्गच्छति किन्तु व्यानः शरीरस्य संरक्षणं करोति सर्वतोमुखः गच्छति अस्माकं देहे गुरुत्वमस्ति अथवा भूमौ गुरुत्वमस्ति अतः कदाचित् वयं पतेम अस्माकं पतन संभावना वर्तते किन्तु पतनं यथा न स्यात् सर्वतः अपि अस्य शरीरस्य धारणं यथा स्यात् तथा यः करोति नाम सः व्यानः अतः अयं विश्वगमनवान् विश्वः इति शब्दस्य सर्वम् इत्यर्थः वर्तते विश्वेषु दिक्षु सर्वासु अपि दिक्षु अस्य गमनं गतिः ऊहयितुं शक्यते इति कृत्वा अयं विश्वगमनवान् अखिलशरीरवर्ति पूर्णं शरीरम् अभिव्याप्य भवति मुख्यं स्थानं तु प्राण अपानयोः मध्ये चतुर्थः वायुः वर्तते उदानः अयं कण्ठस्थाने भवति अयम् उदानः इति किमर्थमुच्यते नाम ऊर्ध्वम् उन्नयति ऊर्ध्वं गच्छति उत्क्रमणवायु यदा यस्य कस्यचन जीवस्य जन्तोर्वा मरणं सम्भवति तदानीं तस्मिन् शरीरे विद्यमानान् अन्यान् प्राणान् अन्यानि इन्द्रियाणि इत्थं मिलित्वा समग्रमपि सूक्ष्मशरीरम् एकस्मात् देहात् उत्थाप्य अन्यद् लोकं वा अन्यद् देहं वा अन्यद् शरीरं गर्भं वा यदा प्रविशति सः नायकः कः भवति नाम उदानः भवति सः एव उत्क्रमणवायुः उत्क्रमणं नाम मरणम् इत्यर्थः यदा यस्य कस्यचन मरणं भवति तदानीम् उदानः नायकरूपेण सर्वानपि उन्नयति अतः सः उदानः इत्युच्यते अन्तिमः पञ्चमश्च वायुः अस्ति समानः समानो नाम कः समान इति नाम किमर्थमागतम् इति चेत् शरीरमध्यगत अशितपीत अन्नादि समीकरणकरः अयं समीकरणं करोति समीकरणं नाम अत्र समानरूपेण विभजनम् समानरूपेण विभजनं नाम किम् इति चेत् अत्र उच्यते समीकरणं तु परिपाककरणं तत् अपक्वमेव अन्तः भवति शरीर अन्तः पदार्थयोग्यत्वं तस्य नास्ति वयम् अन्नं वा जलं वा पानकं वा मधुरं वा कटु वा यत्किञ्चित् भक्ष्यं भोज्यं लेह्यं चोष्यं सर्वविधमपि आहारं यद्वयं मुखं द्वारीकृत्य अन्तः स्वीकुर्मः इदम् अस्माकं जठरं प्रविशति अस्माकं जठरे प्रवेशानन्तरं तत्र वर्तमानः समानः इति संज्ञात्मकः वायुः किं करोति समीकरणं करोति समीकरणं नाम किम् इति चेत् अन्नरसादीनाम् अन्नपानादीनां परिपाककरणं तत् स्थूलरूपेण अन्तः गच्छति तत् यथा रसे रुधिरे शुक्रे पुरीशे इत्यादिषु विभागेषु गच्छेत् पूर्वमपि अस्माभिः विचारः कृतः आसीत् अन्नं यदि खादितं तस्य स्थविष्ठः भागः एकेन रूपेण परिणमते मध्यमः भागः अन्येन रूपेण परिणमते सूक्ष्मः भागः मनोरूपेण परिणमते इत्थम् एकैकमपि आहारभेदम् आहारविशेषम् आदाय वयं पूर्वं विचारं कृतवन्तः तत्र यः कर्ता वर्तते एवं रूपेण विभागं करोति अस्य सारः रसविभागे गच्छेत् अस्य सारः रक्ते गच्छेत् अस्य सारः हृदये गच्छेत् इत्यादि रूपेण सम्यग् रूपेण विभागं यः करोति सः समानः इत्युच्यते एवं रूपेण प्राग्गमनवान् नासायाः अग्रस्थाने भवति सः प्राणः इति अधोगमनवान् यः पाय्वादिस्थाने भवति सः अपानः
सर्वेषु अपि दिग्विभागेषु गन्तुं सामर्थ्यं यस्य वर्तते सः अखिलशरीरवर्ती समग्रं शरीरम् अभिव्याप्य मध्ये भागे विशेषेण यः भवति सः व्यानः। उदानो नाम कण्ठस्थानीयः मरणकालीनः विशेषेण मरणकालीनः सः एतस्मात् देहात् सूक्ष्मशरीरं समग्रमपि उन्नयति। अनन्तरं समानः सः शरीरमध्यभागे जठरे भवति, तत्रैव स्थित्वा अशीतस्य पीतस्य सर्वस्यापि सम्यक् रूपेण विभजनं करोति, समानरूपेण विभजनं करोति इति कृत्वा अयं वायुः समानः इति नाम्ना आहूयते। एवञ्च एकः चेदपि प्राणः अस्य राक्षस क्षमता एकोऽपि प्राणः अस्मिन् देहे प्रविशन् सः पञ्चधा विभक्तो भवति इति पञ्चानां प्राणानां विषये अस्माभिः इदानीं विवेकः लब्धः। एवं रूपेण यथा सुवर्णं वा सलिलं वा स्वयं मूलरूपेण प्रकृतिरूपेण एकं चेदपि कार्यात्मना विकृतेः भेदात् भिन्नं भिन्नं भवति, तथा एकोऽपि प्राणः वृत्तिभेदात् स्वयमेव प्राणापानव्यानोदानसमानरूपेण परिणमते इति जातम्। अन्तिमवारम् एकदा इमं श्लोकं पठामि। प्राणापानव्यानोदानसमान भवत्यसौ प्राणः स्वयमेव वृत्तिभेदात् विकृतेः भेदात् सुवर्ण सलिलादिवत्। विशिष्टछन्दसि अस्ति अयं श्लोकः। अग्रिमं श्लोकं पाठयामि। वागादिपञ्च श्रवणादिपञ्च वागादिपञ्च श्रवणादिपञ्च प्राणादिपञ्चाभ्रमुखानि पञ्च प्राणादिपञ्चाभ्रमुखानि पञ्च बुद्ध्याद्यविद्यापि च कामकर्मणि बुद्ध्याद्यविद्यापि च कामकर्मणि पुर्यष्टकं सूक्ष्मशरीरमाहुः। पुर्यष्टकं सूक्ष्मशरीरमाहुः। समीचीनम्। वागादिपञ्च श्रवणादिपञ्च प्राणादिपञ्चाभ्रमुखानि पञ्च बुद्ध्याद्यविद्यापि च कामकर्मणि पुर्यष्टकं सूक्ष्मशरीरमाहुः। पश्यन्तु, आदौ पदविभागं पश्यामः। वागादि पञ्च, श्रवणादि पञ्च, प्राणादि पञ्च, अभ्रमुखानि पञ्च, बुद्ध्याद्यविद्यादि च कामकर्मणि पुर्यष्टकं सूक्ष्मशरीरम् आहुः इति पदविभाग। अत्र पुर्यष्टकम् इति नाम्ना विवेकः आचार्यैः प्रदर्श्यते। जीवात्मनः अस्मिन् जगति बन्धकम् अस्ति यत् तत् पुरम् इति नाम्ना व्यवह्रियते। तादृशानि पुराणि अष्टौ सन्ति। तानि तानि इति संज्ञा केवलम् एकत्र कार्याः कुर्वन्ति। अतः पुर्यष्टकं, शरीरस्य बन्धकं, पुरी इत्यादि शब्दाः यदा प्रयुज्यन्ते अस्य श्लोकस्य तात्पर्यं वा अथवा अनेन श्लोकेन निरूपितः अंशः अस्माभिः स्मर्तव्यः। क्रमेण पश्यामः। एतावता यदधीतं तस्यैव एवं रूपेण विभागः क्रियते तावदेव। वागादिपञ्च, यानि कर्मेन्द्रियाणि सन्ति, प्रथमा पुरी नाम एषा एव। वागादीनि पञ्च वागादि पञ्च कर्मेन्द्रियाणि यानि सन्ति तानि अत्र वागादि पञ्च इत्यनेन गणेन विवक्षितानि।
वाक् पाणि पाद पायु उपस्थानि एतानि पञ्च कर्मेन्द्रियाणि प्रथम पुरीगणे सन्ति। अनन्तरमस्ति श्रवणादि पञ्च श्रोत्रम् अनन्तरं त्वक् चक्षुः रसना घ्राणम् इति पञ्च ज्ञानेन्द्रियाणि। अहम् आकाशादि उत्पत्तिक्रमेण वदन्नस्मि। इति पञ्च ज्ञानेन्द्रियाणि। प्राणादि पञ्च इदमिदानीमेव अस्माभिः सः श्लोकः दृष्टः। प्राणापानव्यानोदानसमानाः इति पञ्च संज्ञाकाः वायवः प्राणाः प्राणादि पञ्च इति विभागे अस्माभिः अवगम्यन्ते। चतुर्थी पुरी अथवा चतुर्थं पुरम् अस्ति अभ्रमुखानि पञ्च। पश्यन्तु, अभ्रं नाम आकाशः। अभ्रम् आदिः यस्य तान् ते सः अभ्रादिः। अत्र आदिः इति शब्दम् एव वक्तुं मुखम् इति शब्दम् उक्तवन्तः। मुखं नाम आदौ वर्तते, प्रथमे स्थाने वर्तते इति आशयः वर्तते। पृथिवी इत्यादिषु भूतेषु प्रथमस्थाने वर्तते आकाशरूपं भूतम्। अतः अभ्रमेव मुखं यस्य अथवा येषां भूतानां तानि अभ्रमुखानि इत्युच्यन्ते। आकाशः, वायुः, अग्निः, जलं, पृथिवी इति एतानि पञ्च भूतानि इत्युच्यन्ते। एतेषां समूहे आदौ अभ्रमस्ति इति कृत्वा अभ्रमुखानि इति शब्दः उक्तः। अभ्रमुखानि इति अभ्रं मुखं येषां तानि अभ्रमुखानि इत्युच्यन्ते। इति चतस्रः पुर्यः अथवा चत्वारि पुराणि जातानि। पञ्चमं वर्तते बुद्ध्याद्यविद्यापि। अत्र विभागः कर्तव्यः। बुद्ध्यादि अविद्या अपि इति। बुद्ध्यादि इत्यनेन बुद्धिः, निश्चयात्मिका अंतःकरणवृत्तिः, अनन्तरं मनः, संकल्पविकल्पादिरूपा अंतःकरणवृत्तिः, अहङ्कारः, अहम् इत्याकारा वृत्तिः। चतुर्थमस्ति चित्तं। स्वस्य सुखार्थं स्मरणात्मिका या वृत्तिः भवति सा सुखा इत्युच्यते। क्षम्यतां, चित्तम् इत्युच्यते। इत्थं चत्वारः भेदाः बुद्ध्यादि इत्यनेन विषयीक्रियन्ते। तथा च वागादिपञ्च प्रथमं, श्रवणादिपञ्च द्वितीयं, प्राणादिपञ्च तृतीयम्, अभ्रमुखानि पञ्च इति चतुर्थम्। पञ्चममस्ति बुद्ध्यादि। चतुर्णां सङ्ग्रहः कर्तव्यः। अनन्तरं षष्ठं वर्तते अविद्या। अविद्या इति सर्वेषामपि एतेषां मूलं कारणम्। सर्वेषामपि एतेषां मूलकारणीभूता अविद्या या वर्तते एषा एव षष्ठे पुरीस्थाने वर्तते अथवा षष्ठस्य पुरस्य स्थाने वर्तते। सप्तमम् अष्टमं च मिलित्वा उक्तवन्तः कामकर्मणि। कामः नाम इच्छा, अस्माकम् आकाङ्क्षा इच्छा या भवति सा एव अत्र कामः इत्यनेन विवक्षिता। कामः अपि प्रधानः एकः बन्धकः। सर्वमपि सर्वेषामपि अनन्तरम् अत्र अन्तिमत्वेन निरूप्यमाणं लोके प्रधानं संसारभावे मुख्यम् अस्ति कर्म। कर्माणि अपि बहुविधानि अस्माभिः ज्ञायन्ते। विशेषेण त्रिविधानि कर्माणि, सञ्चितं कर्म, प्रारब्धं कर्म, आगामि कर्म इति। अतः एतादृशस्वरूपं कर्म यदस्ति तदपि लोके अष्टमस्थानबन्धकत्वेन प्रसिद्धं वर्तते। अतः एतानि अष्टौ अङ्गानि अथवा एतादृशं यः पदार्थः वर्तते अथवा यद्वस्तु वर्तते लौकिकं प्रापञ्चिकम् अविद्याकल्पितम् इति वा, तत् आत्मनः बन्धकं भवति। इदम् अंशं मनसि निधाय एव पुरी इत्युच्यते। पुरी नाम नगरं। नगरं कथं बन्धकं भवति इति चेत् राजा तत्र मध्ये भवति अथवा यः कश्चन पुरस्य अन्तः भवति चेत् तत्र पुरी तम् आवृणोति। तदेव तद् बन्धकरूपं।
पुरी इव पुरी इदं सर्वं भवति। अतः पुर्यष्टकम् इत्यनेन एतेषाम् अष्टविभागानाम् अष्टपदार्थानामेव ग्रहणं कर्तव्यम्। वागादिपञ्च श्रवणादिपञ्च प्राणादिपञ्च अभ्रमुखानि पञ्च बुद्ध्याद्यविद्यादि च सूक्ष्मशरीरं बुद्ध्यादि अविद्यादि च कामकर्मणी च पुर्यष्टकं सूक्ष्मशरीरम् इत्याहुः। यद्यपि वयं सूक्ष्मशरीरम् इत्यत्र अविद्यायाः कामकर्मणोः अभ्रमुखानां च गणनं न कुर्वन्तः स्म, किन्तु अत्र पुर्यष्टकमिति कदाचित् उपनिषदि भाष्ये वा कश्चन शब्दः आगच्छति, तेन रूपेण इदं मनसि निधाय अविद्या कामकर्मणि पञ्चमहाभूतानि योजयित्वा एतेषां समूहः अथवा प्रत्येकं वा गणः सूक्ष्मशरीरं पुर्यष्टकम् इति नाम्ना उच्यते। तत्र एकत्र भाष्यकाराः सूत्रभाष्यस्य व्याख्याने एवं वदन्ति। पुर्यष्टकेन लिङ्गेन प्राणात् येन सह युज्यते तेन बद्धस्य वै बन्धः मोक्षः मुक्तस्य तेन च इति विभागः वर्तते। तत्र वदन्ति पुर्यष्टकरूपैः प्राणादिभिः सूक्ष्मशरीरैः सः युक्तो भवति, तस्मात् सः तैः बद्धः भवति, अस्मिन् संसारे एव तस्य बन्धनम् अनुवर्तते। पुर्यष्टकेन लिङ्गेन तु तस्य मोक्षः न भवति, अत्रैव सः बद्धः भवति, तस्मात् मोक्षः लब्धव्यश्चेत् पुर्यष्टकस्य त्यागः कर्तव्यः। एतेषाम् अष्टानामपि पदार्थानां पूर्णं कार्यं यदा भवति अथवा यदा विरमन्ते तदानीमेव मोक्षः भवति। अतः पुर्यष्टकस्य त्यागाय जीवः प्रयत्नं कुर्यात् इति वक्तुम् इमां पङ्क्तिं रचितवन्तः। इति पुर्यष्टकस्य विषये विचारः समाप्तः। पुनः योजनां पठामि। वागादिपञ्च श्रवणादिपञ्च प्राणादिपञ्च श्रवण अभ्रमुखानि पञ्च बुद्ध्यादि अविद्या अपि च कामकर्मणि पुर्यष्टकं सूक्ष्मशरीरम् आहुः। इदं सर्वमपि पुर्यष्टकमिति प्राचीनाः विद्वांसः ज्येष्ठाः आचार्याः वदन्ति इति उल्लिखन्ति शङ्कराचार्याः। तत्र इदं सर्वं परित्यज्यते चेदेव आत्मनः सूक्ष्मापेक्षया सूक्ष्मस्य उपलब्धिः ज्ञानं भवति इति निरूपणस्य अभिप्रायः वर्तते। पुनः श्लोकं पठामि। वागादिपञ्च श्रवणादिपञ्च प्राणादिपञ्च भ्रमुखानि पञ्च बुद्ध्याद्यविद्यापि च कामकर्मणि पुर्यष्टकं सूक्ष्मशरीरमाहुः। विमला भगिनी, इममेव श्लोकं पुनः वदन्ति वा एकदा? वागादिपञ्च श्रवणादिपञ्च प्राणादिपञ्चाभ्रमुखानि पञ्च बुद्ध्याद्यविद्यापि च कामकर्मणि पुर्यष्टकं सूक्ष्मशरीरमाहुः। समीचीनम्। अग्रिमं श्लोकं पाठयामि। सूक्ष्मशरीरस्य विषये एव अनुवर्तनं भवति। इदं शरीरं शृणु सूक्ष्मसंज्ञितम्। इदं शरीरं शृणु सूक्ष्मसंज्ञितम्। लिङ्गं त्वपञ्चीकृतभूतसंज्ञितम्। लिङ्गं त्वपञ्चीकृतभूतसम्भवम्। सवासनं कर्मफलानुभावकम्। सवासनं कर्मफलानुभावकम्। स्वाज्ञानतो नादिरुपाधिरात्मनः। स्वाज्ञानतो नादिरुपाधिरात्मनः। समीचीनम्। सुन्दरः श्लोकः। इदं शरीरं शृणु सूक्ष्मसंज्ञितम् लिङ्गं त्वपञ्चीकृतभूतसम्भवम् सवासनं कर्मफलानुभावकम् स्वाज्ञानतो नादिरुपाधिरात्मनः इति श्लोकः वर्तते। अत्र पदविभागं कुर्मः।
इदं शरीरं शृणु सूक्ष्मसंज्ञितं लिङ्गं तु अपञ्चीकृतभूतसम्भवं सवासनं कर्मफलानुभावकं स्वाज्ञानतः अनादिः उपाधिः आत्मनः इति श्लोकस्य पदविभागः वर्तते। अत्र अन्वयः कर्तव्यश्चेत् सूक्ष्मसंज्ञितम् अपञ्चीकृतभूतसम्भवं सवासनं कर्मफलानुभावकम् इदं शरीरं तु शृणु स्वाज्ञानतः आत्मनः अनादिः उपाधिः इति। अत्र एवं योजना वर्तते। गुरुः शिष्यस्य कृते पुनरपि स्मारयन्ति सूक्ष्मशरीरस्य आकारम्। इदं सूक्ष्मं शरीरं किं करोति इति चेत् आत्मनि अविद्यमानम् अंशम् आरोपयति इति अभिप्रायः वर्तते ग्रन्थकाराणां। कथम् आरोपयति इति चेत् इदं शरीरं शृणु सूक्ष्मसंज्ञितम् एतावत्पर्यन्तं यस्य निरूपणं कृतमस्ति वायूनां पंच कर्मेन्द्रियाणां पंच ज्ञानेन्द्रियाणां बुद्धेः मनसश्च यद् निरूपणं कृतमस्ति अथवा पुर्यष्टकम् इत्यत्र अष्टानां समूहाः ये निरूपिताः तेषां समूहं सूक्ष्मम् इति जानातु। सूक्ष्मसंज्ञितं सूक्ष्मम् इति संज्ञा अथवा सूक्ष्मः इति संज्ञा यस्य वर्तते तत् सूक्ष्मसंज्ञितम्। इदं शरीरं सूक्ष्मसंज्ञितं वर्तते। सूक्ष्मशरीरमिति अस्य प्रसिद्धं नाम इत्यभिप्रायः। इदं च अपञ्चीकृतभूतसम्भवं सवासनं कर्मफलानुभावकम्। पूर्वमस्माभिः पञ्चीकरणप्रक्रिया इति एका दृष्टा। तत्र पञ्चीकरणानन्तरमेव अपञ्चीकृतानां सूक्ष्मभूतानां स्थौल्यभावः दृश्यते। तानि सूक्ष्माणि एव भवन्ति। यदि पदार्थः सूक्ष्मः भवति तर्हि तस्य व्यवहारयोग्यता पूर्णा न भवति। तस्य व्यवहारयोग्यता सम्पादनार्थं त्रिमुखीकरणं वा क्षम्यतां त्रिवृत्करणं वा पञ्चीकरणं वा लोके निरूप्यते। तथा निरूपितेषु पञ्चीकरणमपि अन्यत्। द्विधा विधाय चैकैकं चतुर्धा प्रथमं पुनः सस्येतरद्वितीयांशैर्योजनात् पञ्चपञ्चते इति श्लोकेन पूर्वम् अस्माभिः पञ्चीकरणप्रक्रिया दृष्टा। किन्तु पञ्चीकरणात् प्रागेव इदं उत्तिष्ठति। यत् स्थूलशरीरमस्ति तत्तु पञ्चीकरण अनन्तरम् उत्पद्यते। तत्र स्थूलशरीराणि नाम जरायुजानि, अण्डजानि, स्वेदजानि, उद्भिज्जानि इति यानि शरीराणि सन्ति तानि शरीराणि अथवा तत्शरीरं पञ्चीकृतैः भूतैः जायते। किन्तु यत् सूक्ष्मसंज्ञितं सूक्ष्मशरीरम् इति नाम यस्य वर्तते तत्तु अपञ्चीकृतैः भूतैरेव। यदा भूतानि स्वस्वरूपरूपेण भवन्ति तदानीं एकं क्षणं तदानीं व्यवहारयोग्यता न भवति। किन्तु सूक्ष्मशरीरं तु अपञ्चीकृतभूतेभ्यः तन्मात्रेभ्यः उत्तिष्ठति। इदं सूक्ष्मशरीरमेव सर्वेषु शरीरेषु सञ्चरति। एकं स्थूलं शरीरं गच्छति, तत्र स्वकीयं कर्माणि अनुभूय अन्यत् शरीरं प्रवहति गच्छति। तथा गच्छति यदा कर्म अनुसृत्यैव तद्गच्छति इति विशेषः। वयम् आत्मा गच्छति इति कदाचित् वदामः। किञ्चित् ज्ञानवन्तः अपि यदा स्थूलशरीरत्यागः क्रियते तदानीम् आत्मा गच्छति इति वदामः। तदानीं केवलम् आत्मनः गमनमिति न वक्तव्यम्। तत्र एतैः सूक्ष्मशरीरस्य अवयवैः अवच्छिन्नस्य आत्मनः एव प्रवासः गमनम् इति अस्माभिः ज्ञातव्यम्। तत्र एतानि सूक्ष्मशरीरस्य अवयवानि अथवा अङ्गानि
बहून् उपाधीन् कल्पयन्ति। कथम् इति पश्यन्तु। एतानि कथम् एकस्य आत्मनः सम्बन्धीनि भवन्ति इति चेत् सवासनं कर्मफलानुभावकं लिङ्गशरीरम् इति शब्देन सः अंशः अस्माभिः ज्ञायते। तत्र जागृतावस्थायाम् अथवा पूर्वेषु जन्मसु यत्किञ्चित् कर्मादिकं कृतं स्यात् तस्य सर्वस्यापि वासनाः अन्तःकरणसंस्काराः अस्मिन् सूक्ष्मशरीरे भवन्ति एव। तदनुसृत्य एव अन्यदन्यत् शरीरम् अस्माभिः लभ्यते। कर्मफलानुभावकं कर्मणः फलम् अस्ति सुखं दुःखं च। तत् यत्किञ्चिदपि स्यात् तत् अनुभोक्तुम् अस्माकं कृते साहाय्यं करोति अथवा अनुभव साधनं भवति, अधिष्ठानं भवति। इदं सूक्ष्मशरीरमेव। अतः पदं प्रयुक्तं कर्मफलानुभावकं। सवासनं कर्मफलानुभावकं। स्व अज्ञानतः अनादिरुपाधिः आत्मनः कल्प्यते। पश्यन्तु, आत्मा यः वर्तते, अहम् आत्मा, मदीयं वास्तविकं स्वरूपं न जानामि। तस्मात् कारणात् इदं सूक्ष्मशरीरं मदि अज्ञानतः अनेकविधम् उपाधिं जनयति। तत्र अन्यत् उपाधिः इति न अभिप्रायः। स्वयं इदं सूक्ष्मशरीरमेव उपाधिः। इदमेव लिङ्गशरीरं, सूक्ष्मशरीरम् इत्यादि नाम्ना उच्यते। इदमेव एकस्य आत्मनः उपाधिः भवति। यतः इदानीम् अस्माकं सिद्धान्तानुरोधेन एकः आत्मा विभुः सर्वव्यापी वर्तते। यदि एकः एव आत्मा सर्वव्यापी वर्तते तर्हि सर्वत्र विद्यमानाः जनाः सर्वं विचारं जानीयुः। सत्यं खलु? अहम् अत्रापि अस्मि, अन्यत्रापि अस्मि, परत्रापि अस्मि इति चेत् सर्वत्र विद्यमानः अहमेव चेत् सर्वत्र विद्यमानम् अंशं जानीयाम्। किन्तु तथा न भवति। किमर्थं तथा न भवति इति चेत् एतादृशम् अवच्छेदकमस्ति इति कृत्वा। इदं सूक्ष्मशरीरं मम अवच्छेदकरूपेण कार्यं करोति इति कारणात् सर्वत्र विद्यमानानां पदार्थानां ज्ञानं मम कृते न भवति। आत्मनः विभुत्वमपि तदानीं संरक्षितं भवति। जीवः अल्पज्ञः एककालावच्छेदेन एकं विचारं जानाति, विषयीकरोति इत्यपि अंशः समर्थितः भवति। अतः इदं सूक्ष्मसंज्ञितं शरीरं शृणु, लिङ्गम् इत्यपि संज्ञां जानातु, अपञ्चीकृतभूतसम्भवमिदम् इति उक्त्वा इदं सवासनं पूर्वेषु जन्मसु अस्माभिः कृतम् अनुवर्तयति। कर्मफलानुभावकं सुखदुःख अनुभवार्थम् अधिष्ठानभूतम् आयतनभूतं। स्व अज्ञानतः अनादिः उपाधिः आत्मनः। अयम् अनादिः उपाधिः इदानीम् अद्य उत्पन्नं तादृशः उपाधिः इति न। लोके आकाशः सर्वव्यापी वर्तते। सर्वव्यापिनः आकाशस्य उपाधयः के के इति चेत् एकं घटस्य निर्माणं करोमि चेत् सः घटः आकाशस्य उपाधिर्भवति। तत्र एतादृशं घटः नासीत्, अयम् उत्पन्नः घटः। उत्पन्नः घटः आकाशादीनाम् उपाधिः इति स्यात्। किन्तु जीवस्य कृते, आत्मनः कृते तु अनादिः उपाधिः भवति। इदं सूक्ष्मशरीरम्। अतः वयं जीवः अपि अनादिः इति वदामः। एकस्य जीवात्मनः जीवत्वं कथमागच्छति इति चेत् यदि सः सूक्ष्मशरीरेण अवच्छिन्नः स एव तदानीमेव सः जीवः। इदं शरीरम् अथवा इदं सूक्ष्मशरीरम् अथवा जीवत्वम् इत्येतत् कदा आरब्धम् इति वक्तुं न शक्नुमः। संसारः अनादिः। अतः अनादिपदार्थेषु जीवस्यापि अन्तर्भावः वर्तते। जीवैषो विशुद्धाचित् तथा जीवेशयोर्भिदा अविद्या तच्चितोर्योगः षडस्माकम् अनादयः इत्यत्र जीवस्यापि स्मरणं वयं ज्ञातुं शक्नुमः इति अनेन श्लोकेन सूक्ष्मशरीरस्य अथवा लिङ्गशरीरस्य वर्णना जाता। अत्र
वासनाः इति यदस्ति तेन संस्काराः विवक्षिताः। अन्तःकरणे जागृत्कालीनाः अनुभवाः यान् संस्कारान् जनयन्ति ते सूक्ष्मरूपेण अन्तःकरणेव निष्ठाः भवन्ति। तैः सहितमेव अग्रिमं फलम् अस्मै किं दातव्यम् इति निश्चित्य ते कार्यं कुर्वन्ति। तादृशाः संस्काराः। अनन्तरं कर्म कर्म इत्येतत् अदृष्टरूपं तच्च पुण्यं कर्म भवितुमर्हति, पापात्मकं कर्म भवितुमर्हति। तदेव पुण्यपापादिरूपेण तत्फलरूपेण वा अदृष्टरूपेण अस्मिन् लिङ्गशरीरे लीनं भवति। लीनं सत् काले काले सुखं वा दुःखं वा स्वकीयं फलम् उत्पादयति इति विशेषः। इत्थं सूक्ष्मशरीरस्य निरूपणम् आचार्यैः एतावत्पर्यन्तैः श्लोकैः कृतं वर्तते। तत्र कर्मेन्द्रियाणां ज्ञानेन्द्रियाणां पञ्चप्राणानां विषये निरूपणं कुर्वाणाः कृत्वा ततः विस्तरेण संग्रहेण च सूक्ष्मशरीरस्य निरूपणं कृतवन्तः। किमर्थम् एतेषां शरीराणां निरूपणं क्रियते इति चेत् अस्य त्यागः कर्तव्यः अस्ति। यावत्पर्यन्तम् अस्य शरीरस्य शुद्धस्वरूपत्वं नास्ति इति न ज्ञायते तावत्पर्यन्तम् अस्य त्यागः न कर्तुं शक्यते। अतः यथा इदं ज्ञात्वा त्यजेयुः साधकाः तथा ज्ञानं दातुम् एतेषां श्लोकानां निरूपणे प्रयत्नः वर्तते। एतावत्पर्यन्तम् उक्तेषु अंशेषु यदि प्रश्नः अस्ति प्रष्टुं शक्नुवन्ति। आम् आचार्य, आं पृच्छन्तु। अत्र पुर्यष्टकम् इति भवति, आम् परन्तु एतत् सर्वम् अविद्यायाः एव अन्तर्भवति खलु? अविद्या कार्ये अन्तर्भवति। अविद्या इति मूलं कारणं। कारणस्य कार्याणि भवन्ति, बहूनि कार्याणि। बहुषु कार्येषु इदम् अन्तर्भवति। साक्षात् आत्मसम्बन्धः एतेषां सर्वेषाम् अस्ति इत्यर्थः। अतः आत्मनः बन्धकानि भवन्ति इति उक्तम्। तस्मात् पुर्यष्टकम् इति। तस्मात् पुर्यष्टकम् इति। अस्तु। अस्तु तर्हि अत्र समापयामः। अनन्तरमपि प्रश्नान् प्रष्टुं शक्नुवन्ति। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। धन्यवादः। नमः। धन्यवादः।